शुद्ध आचमनीयम् समर्पयामि नैवेद्यम् समर्पयामि मध्ये मध्ये अमृतपानीयम् समर्पयामि उत्तरापोषणम् समर्पयामि सुवर्णमन्त्रपुष्पम् समर्पयामि प्रदक्षिणनमस्कारान् समर्पयामि अनया ध्यानावाहनादि षोडशोपचारपूजया भगवान् सर्वात्मकः श्री सत्यनारायणस्वामिने नमः। सुप्रीतो सुप्रसन्नो वरदो भवतु। श्री सत्यनारायणस्वामि पादुकार्पितमस्तु। उद्वासनम् यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः। मण्टपदानम् पुनः प्राणानायम्या श्रीपरमेश्वरप्रीत्यर्थम् स्वर्णस्वर्चितप्रतिमा मण्टपदानम् करिष्ये। श्रीसत्यनारायणस्वरूपस्य ब्राह्मणस्य उभाभ्याम् पाद्यम् समर्पयामि। ब्राह्मणस्य